अभिवादे अहमस्मि गवीश द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। प्रधानमन्त्रिणः नरेन्द्रमोदिनः रशिया राष्ट्रपतेः पुतिन् इत्येतस्य च मिथः द्विपक्षीयवार्ता अद्य परस्परं हेताधृतेषु क्षेत्रीयेषु वैश्विकप्रकरणेषु भवेत् चर्चा। राष्ट्रपति भवने रशिया राष्ट्रपतेः पुतिन् इत्येतस्य औपचारिकं स्वागतमद्य जायेत। राजघट्टे महात्मा गान्धीवर्यस्य समाधौ अर्पितं कुर्यात् पुष्पाञ्जलिं। पुतिन् इत्येतस्य सम्मानने राष्ट्रपति भवने अद्य विशिष्टभोजस्य आयोजनम्। संसदः शीतकालिकसत्रस्य पञ्चमं दिनम् अद्य। राज्यसभायां तावत् महिला सम्बद्धेषु विधेयकेषु अद्य चर्चा सम्भाव्यते। सकलगृहोत्पादानाम् अथ अपचीयमानमहार्घतायां निक्षेपमितेः उद्घोषणमद्य जायेत। रिजर्व बैंक ऑफ इंडिया इत्यस्य मौद्रिकनीतिसमितेः उपवेशनस्य अनन्तरं गवर्नर पदासीनः कुर्यात् निर्णयोद्घोषणम्। FIH हॉकी प्रो लीग इत्येतस्यां श्रृङ्खलायां पुरुषवर्गीयायां विश्वचषकप्रतियोगितायाम् अद्य उपान्त्यचक्रे भारतं बेल्जियं दलं सम्मुखीकुर्यात्। प्रतियोगितायां भारतेन साम्प्रतं यावत् कृतं सर्वाधिकम् उत्कृष्टं प्रदर्शनम्। सम्प्रति वार्ताः विस्तृतीकृताः। रशिया देशस्य राष्ट्रपतिः व्लादिमीर् पुतिन् इत्यसौ द्विदिवसीययात्रार्थं भारतं सम्प्राप्तवान्। विमानपत्तने तदीयं भव्यं स्वागतम् अभवत्। प्रधानमन्त्री नरेन्द्र मोदी स्वयं तदीयस्वागतार्थं तत्र प्राप्तः आसीत्। रशिया देशस्य राष्ट्रपतेः स्वागतक्रमे भारतीय संस्कृतेः विशिष्टं निदर्शनम् अभवत्। अवधानयोग्यमस्ति यत् रशिया राष्ट्रपतेः व्लादिमीर् पुतिन् इत्यस्य एषा यात्रा प्रधानमन्त्रिणः नरेन्द्रमोदिनः निमन्त्रणे जायमाना अस्ति। एतस्मिन् हि यात्रावधौ असौ 23तमे भारत-रशिया शिखरवार्ताक्रमे सहभागितां कुर्यात्। उभयोः देशयोः मिथः रक्षा-सुरक्षा व्यापारसदृशेषु क्षेत्रेषु विशिष्टा चर्चा भवेत् इति सूच्यमानमस्ति। रशिया राष्ट्रपतिः व्लादिमीर् पुतिन् इत्यसौ द्विदिवसीयायां भारतयात्रायाम् अस्ति। यात्रायाः प्रथमे चरणे असौ लोककल्याणमार्गस्थितं प्रधानमन्त्रिणः आवासं प्राप्तवान्। प्रधानमन्त्री नरेन्द्र मोदी च स्वीये आवासे राष्ट्रपतेः स्वागतं विहितवान्। रशिया राष्ट्रपतिः तावत् अद्य दिल्ल्यां प्रधानमन्त्रिणा मोदिना सह 23तमे भारत-रशिया शिखर वार्ताक्रमे सहभागितां कुर्यात्। रशिया देशस्य राष्ट्रपतेः व्लादिमीर् पुतिन् इत्येतस्य अद्य प्रातः राष्ट्रपतिभवने औपचारिकं स्वागतं समाचरितं स्यात्। असौ राजघट्टे महात्मा गान्धीवर्यस्य समाधिस्थले पुष्पाञ्जलिम् अपि अर्पयेत्। तत्रैव राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या अद्य सायं रशिया राष्ट्रपतेः पुतिन् इत्येतस्य सम्मानने विशिष्टस्य भोजस्य अपि आयोजनं कुर्यात्। अवधेयं यत् भारत-रशिया देशौ स्वीयरणनीतिकसहभागिता सम्बद्धायाः घोषणायाः 25तमीं वर्षपूर्तिं परिपालयतः इति। नवदिल्ल्यां भारतस्य रक्षामन्त्री राजनाथ सिंहः अथ रशिया देशस्य रक्षामन्त्री आन्द्रेई बेलोसोव् इत्यसौ च भारत-रशिया अन्तःप्राशासनिकायोगस्य 22तमस्य सैन्यप्रविधिसहयोगसम्मेलनस्य संयुक्ताध्यक्षतां कृतवन्तौ। उपवेशने उभाभ्यां देशाभ्यामपि परस्परं सम्बन्धाः सहकारमूल्याधृताः पारस्परिकसम्मानाधृताः च सूचिताः। राजनाथ सिंहः तावत् उच्चप्रविधिक्षेत्रेषु सहयोगवर्धनस्य आवश्यकतां तत्र सबलम् उपस्थापितवान्। रशिया देशीयः च रक्षामन्त्री आश्वासनं प्रकटितवान् यत् रशिया देशः भारतस्य रक्षोत्पादनक्षेत्रे आत्मनिर्भरताक्रमे सर्वथा समर्थनं कर्तुं सिद्धमस्ति। 26-अधिक-2000तमे वर्षे रशिया देशे आयोक्ष्यमाणस्य
त्रयोविंशतितमसत्रस्य साध्यक्षतां कर्तुम् असौ राजनाथसिंहवर्यमपि आमन्त्रितवान्। उपवेशनस्य अन्ते च उभावपि मन्त्रिणौ 22तमसत्रगतेषु सहमतिप्रपत्रेषु हस्ताक्षराणि कृतवन्तौ। एकं राष्ट्रम् एकं निर्वाचनम् इत्याख्ये प्रसंगे संयुक्त संसदीय समित्याः उपवेशनं संसद्भवन परिसरे आयोजितं गतम्। एतस्मिन् हि उपवेशने विद्यायोगस्य अध्यक्षं दिनेश माहेश्वरीं समेत्य विद्यायोगस्य सदस्याः प्रतिभागितां विहितवन्तः। सर्वेपि तत्र एकं राष्ट्रम् एकं निर्वाचनम् इत्येतस्य प्रस्तावस्य व्यावहारिकपक्षगतान् निष्पक्षतापरान् स्वविचारान् समुपस्थापितवन्तः। उपवेशनस्य अनन्तरं संयुक्त संसदीय समितेः अध्यक्षः प्रेमप्रकाश चौधरी इत्यसौ संसूचितवान् यत् एकं राष्ट्रम् एकं निर्वाचनम् इत्येतस्मिन् सन्दर्भे समितिः सततं परामर्शान् स्वीकुरुते। विद्यायोगस्य परामर्शाः संयुक्त संसदीय समित्यै महत्वपूर्णाः सन्ति इति। महत्वपूर्ण है वन नेशन वन इलेक्शन का ये सब्जेक्ट और देश के हित में है होना, क्योंकि इससे बहुत सारी जो तकलीफें हैं वो ख़त्म हो जाएंगी, चाहे इकोनॉमिक एस्पेक्ट हो चाहे गवर्नेंस का हो। तो इसीलिए सारे मेंबर्स अभी तो अपने क्वेश्चन पूछ रहे हैं कॉन्स्टिट्यूशनलिटी वगैरह पे, तो बहुत ही अच्छी तरह से एग्जामिन हो रहा है। कमेटी सबको बहुत सफिशिएंट टाइम दे रही है अपनी बात बताने के लिए। संसदः शीतकालिकसत्रस्य पञ्चमे दिने अद्य विभिन्नमन्त्रालयैः सम्बद्धानां संसदीयसमितीनां प्रतिवेदनानि उपस्थापितानि स्युः। राज्यसभायाः कार्यसूचौ कार्यस्थलेषु महिलाभिः सह भेदभावसम्बद्धे विधेयके अद्य चर्चा सम्भाव्यते। तत्रैव खाद्यसुरक्षासन्निभेषु प्रकरणेषु निजीसदस्यानाम् अनेकानि विधेयकानि अत्र समाहितानि सन्ति। तत्रैव लोकसभायाम् ऐषमः स्वास्थ्यसुरक्षातः राष्ट्रियसुरक्षोपकरविधेयकम् अपि कार्यसूचौ स्थापितमस्ति। तावत् मानसिकस्वास्थ्यकृषिपरिष्कारखेलविकासशिक्षासम्बद्धं परिष्कारम् अथ सार्वजनिकस्वास्थ्ये केन्द्रितानि निजीसदस्यविधेयकानि अपि तत्र सूचीबद्धानि सन्ति। संसदः शीतकालिकसत्रस्य चतुर्थे अर्थात् गतदिने लोकसभायाः कार्यजातं सुचारुरूपेण प्रवर्तितम्। केन्द्रीय परिवहन राजमार्गमन्त्री नितिन गडकरी गतदिने लोकसभायां प्रश्नकालावधौ विद्युद्वाहनानां वृद्धिं सुरक्षाम् अथ विनियमन सम्बद्धान् विषयान् आलक्ष्य सदस्यैः पृष्टान् प्रश्नान् समुत्तरितवान्। Sales rates was faster than IC engines in 2024 and 2025. EV car increased by 20.8% and petrol and diesel by 4.2%. Two-wheeler EVs increased by 33% and petrol and diesel by 14%. There are three-wheelers EVs by 18% and petrol and diesel by 6%. Sir, in Karnataka, the EV growth is 16.6% and Bengaluru, it is 9.9%. Indian EV market potential is of 20 lakh crores by 2030. तत्रैव गतदिने स्वास्थ्यसुरक्षातः राष्ट्रियसुरक्षोपकरविधेयकं चर्चार्थम् अभ्युपगमनार्थं च लोकसभायाम् उपस्थापितवती वित्तमन्त्रिपदासीना निर्मला सीतारामन्वर्या उक्तवती यत् एतस्य विधेयकस्य प्रमुखम् उद्देश्यं स्वास्थ्यसुरक्षायै राष्ट्रियसुरक्षायै च संसाधनानां स्रोतसङ्कलनम् अस्ति इति। दैनिकजीवने उपयुज्यमानेषु आवश्यकवस्तुषु न कथमपि अतिरिक्तकरः प्रवर्तयिष्यते। वस्तुतः तेषु एव हानिकारकवस्तुषु अतिरिक्तकरः प्रवर्तयिष्यते यानि स्वास्थ्ये दुष्प्रभावम् उत्पादयन्ति। यथा तम्बाकू इत्यादीनि हानिकारकोत्पादानि सन्ति। यत्र अतिरिक्तकरग्रहणनियमः प्रवर्तयिष्यते एतस्य एकम् अंशं राज्यप्रशासनानि अपि ग्रहीष्यन्ति इति अवधानयोग्यम्। रिजर्व बैंक ऑफ इंडिया इत्येतस्य मौद्रिकनीतिसमितेः त्रिदिनात्मकस्य उपवेशनस्य अनन्तरम् अद्य उपवेशनावधौ गृहीताः निर्णयाः घोषिताः भवेयुः। उपवेशनमेतत् डिसेम्बर् मासस्य तृतीये दिनाङ्के समारब्धमासीत्। समितेः अध्यक्षः अथ रिजर्व बैंक ऑफ इंडिया इत्येतस्य अध्यक्षः संजय मल्होत्रा इत्यसौ अद्य प्रातः 10 वादने उपवेशने गृहीतान् परिणामान् उद्घोषयेत्। अवधेयं यत् एतत् उपवेशनम् ऐषमः वित्तवर्षस्य पञ्चमं द्वैमासिकं समीक्षोपवेशनमस्ति इति। देहली स्थिते श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालये छात्र परिषदः आदर्शभूता निर्वाचन प्रक्रिया अनतिचिरम् एव सम्पन्नतां गता। निर्वाचनाधिकारिणा प्रोफेसर परमानंद भारद्वाजेन सूचितं यत् निर्वाचनम् आदर्शरूपेण शान्तिरूपेण च
सुसम्पन्नम्। निर्वाचनप्रक्रियायां 19 पदेभ्यः प्रत्यक्षमतदानप्रक्रिया आयोजिता। सर्वैः प्रतिभागिभिः आदर्श आचारसंहितायाः परिपालनं कृतम्। निर्वाचनसमितिसंयोजकेन डॉक्टर दिनेश यादवेन उक्तं यत् देशे विविधेषु विश्वविद्यालयेषु निर्वाचनप्रक्रिया सम्पद्यते। तत्र धनस्य अपव्ययः, बहुविधं प्रदूषणं च दृश्यते। परम् अत्र नाम संस्कृतविश्वविद्यालये काचित् विशिष्टा निर्वाचनप्रक्रिया सम्पन्ना। प्रत्याशिनः कुत्रापि फलकादीनां लेपनं न कृतवन्तः। केवलं व्यक्तिगतरूपेण एव मतदानार्थं छात्रेभ्यः ते प्रेरितवन्तः। राजनीतिकसङ्घटनानां बाह्यजनानां च हस्तक्षेपः तत्र कथमपि न जातः। परिसरः पूर्णतः स्वच्छः, व्यवस्थितश्च रक्षितः। अन्यविश्वविद्यालयानां कृते वस्तुतः एषा प्रक्रिया आदर्शभूता, अनुकरणीया च वर्तते इति। यूनाइटेड नेशन्स सस्टेनेबल डेवलपमेंट गोल्स इत्येतस्मिन् सन्दर्भे चर्चार्थं गुजरातराज्यस्य गान्धीनगरे समर्पण आर्ट्स एंड कॉमर्स कॉलेज इत्याख्ये महाविद्यालये एकदिवसीयस्य बहुविषयकस्य आरोहण इत्याख्यस्य अन्ताराष्ट्रियसम्मेलनस्य आयोजनम् अनतिचिरम् एव अभवत्। एतस्मिन् सम्मेलने भारतेन सह पोलैंड, केन्या, अफगानिस्तान इत्येतेषां देशानां विषयविशेषज्ञाः, शोधकर्तारः च समुपस्थिताः जाताः। एतस्मिन् सम्मेलने सार्धैकशताधिकाः प्रस्तुतयः प्रत्यक्षतया 90 च प्रस्तुतयः अध्यन्तरजालान्तरमाध्यमेन अभवन्। आयोजक महाविद्यालयस्य प्राचार्यः डॉक्टर आशीष जनकराय दवे वर्यः सम्मेलनस्य आरम्भे स्वागतभाषणेन सह बीजवक्तव्यमपि तत्र प्रस्तुतवान्। अनतिचिरम् एव आयोजिते तस्मिन् अन्ताराष्ट्रियसम्मेलने गुजरातराज्यस्य पूर्वमुख्यमन्त्री अथ गान्धीनगर चैरिटेबल ट्रस्ट इत्यस्य समन्वयकर्ता न्यासी शंकरसिंह वाघेला इत्यसौ अध्यक्षत्वेन उपस्थितः आसीत्। गुजरात राज्य संस्कृत बोर्ड इत्यस्य अध्यक्षः हिमांजय पालीवाल वर्यः अपि तत्र मुख्य अतिथिरूपेण उपस्थितः जातः। स्वीय भाषणे असौ कथितवान् यत् भारतीय संस्कृत्यां सर्वदा समुपस्थितां वसुधैव कुटुम्बकम् इत्येतां भावनाम् अथ भारतीय भाषाः संस्कृतिं च यदा वयं रक्षिष्यामः तदा नूनमेव सतत विकासः स्यात् इति। भारतस्य भाषा संस्कृतम्, किन्तु भारतस्य जनाः वदन्ति वाय संस्कृतम्। संस्कृत केवलम भाषा नास्ति, ज्ञान भाषा अस्ति। आज हम देख रहे हैं पूरे विश्व में योग को स्वीकार किया है, किंतु योगस्य भाषा संस्कृतम। आज पूरा विश्व आयुर्वेद को स्वीकार कर रहा है, आयुर्वेद से भाषा संस्कृतम। यूनेस्को ने गीता को स्वीकार किया, गीतायाः भाषा संस्कृतम। नाट्यशास्त्र से भाषा संस्कृतम, अर्थशास्त्र भाषा संस्कृतम। यानी बहुविषयक चिंतनम यद भविष्यति, जो चिंतन हम मंथन करेंगे हम अपनी भारतीय दृष्टिकोण से करें। भारतीय की जो संस्कृति है, परंपरा है, संस्कार है, उस दृष्टिकोण से हम विचार करेंगे तो मुझको लगता है कि हम निश्चित रूप से आरोहण की तरफ जाएंगे। FIH पुरुष जूनियर हॉकी वर्ल्ड कप इत्येतस्यां प्रतियोगितायाम् अद्य भारतीयदलस्य साम्मुख्यं बेल्जियम दलेन समं भवेत्। एतस्यां हि प्रतियोगितायां भारतेन चिली, ओमान, स्विट्जरलैंड दलानि पराजित्य नॉकआउट इति क्रमे प्रवेशः प्राप्तः अस्ति। एतस्यां प्रतियोगितायां भारतीयदलेन साम्प्रतं यावत् सर्वाधिकम् उत्कृष्टं प्रदर्शनं कृतम् इति अवधानयोग्यम्। एतत् हि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।